श्रीभगवानुवाच नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः अज्ञानेनावृतज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नासितमत्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्तः पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनि चैव स्वपाके च पंडिताः समदर्शिनः इहैभित्तिर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समः ब्रह्म तस्मात् ब्राह्मणे ते स्थितः हरि ओम् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण